श्रीगुरुभ्यो नमः। श्रीमद्वाल्मीकिरामायणे अयोध्याकाण्डे 12 सर्गः। यात्रादानं ततः शासनमाज्ञाय भ्रातुः प्रियकरं शुभं गत्वा सा प्रवेशासु सुयज्ञस्य निवेशनं तं विप्रमज्ञागारस्थं वन्दित्वा लक्ष्मणो अब्रवीत् सखे अभ्यागच्छ पश्य त्वं वेश्म दुष्करकारिणः। ततस्तस्यामुपास्ताय गत्वा सौमित्रिणा सह जुष्टं तत्प्राविशल्लक्ष्म्या रम्यं रामनिवेशनं तमागतं वेदविदं प्राञ्जलिः सीतायाः सह सुयज्ञमपि चक्रामा राघवोऽग्निविवार्चितं जातरूपामयैर्मुख्यैः अङ्गदैः कुण्डलैः शुभैः सहेमसूत्रैर्मणिभिः केयूरैर्वलरैरपि अनैच्छारत्नैर्बहुभिः काकुत्सः प्रत्यपूजयत् सुयज्ञं सा तद्दुवाच रामः सीता प्रचोदितः हारं च हेमसूत्रं च भार्यायै साम्यहारय रसनां चाधुना सीता दातुमिच्छति ते सखे अङ्गदानि विचित्राणि केयूराणि शुभानि च प्रयच्छतं सखे तुभ्यं भार्यायै गच्छति वनं पर्यङ्कामग्र्यास्तरणं नानारत्नविभूषितं तमपीच्छति वैदेही प्रतिष्ठापयितुं त्वयि नागः शत्रुं जयो नाम मातुलोऽयं ददौ मम तं ते गजसहस्रेण ददामि द्विजपुङ्गव इत्युक्तः स तु रामेण सुयज्ञः प्रतिगृह्य तत् रामलक्ष्मणसीतानां प्रयुयोजाशिषः शुभाः अथ भ्रातरमव्यग्रं प्रियं रामः प्रियं वदं सौमित्रिं तमुवाचेदं ब्रह्मैव त्रिदशेश्वरम् अगस्त्यं कौशिकं चैव तावुभौ ब्रह्मणोत्तमौ अर्चयाहुया सौमित्रे रत्नैः सस्यमिवाम्भुभिः तर्पयस्य महाबाहो गोसहस्रैच्छमानद सुवर्णैः जरततैश्चैव मणिभिश्च महाधनैः कौसल्यां च या आशीर्भिः भक्तः पर्युपतिष्ठति आचार्यस्तैत्तिरीयाणाम् अभिरूपस्य वेदवित् तस्य यानं च दासी च सौमित्रे सम्प्रदापय कौशेयानि च वस्त्राणि यावत् तुष्यति सद्विजः सूतचित्ररथाचार्यः सचिवः शुचिरोषितः तोषयैनं महर्षैश्च रत्नैर्वस्त्रैर्धनैस्तथा पशुकाभिश्च सर्वाभिः गवां दशशतेन च ये चेमे खटकालापा बहवो दण्डमाणवाः स्वाध्यायशीलत्वात् नान्यत् कुर्वन्ति किञ्चन अलसाः स्वादुसकामाश्च महतां चापि सम्मताः तेषामशीति यानानि रत्नपूर्णानि दावय शालिवाः सहस्रं च द्वेषते भद्रकांस्तथा व्यञ्जनार्थं च सौमित्रे गोसहस्रमुपाकुरु मेखलीनां महासङ्गः कौसल्यां समुपस्थितः तेषां सहस्रं सौमित्रे प्रत्येकं सम्प्रदापय अम्बामया च सा नन्देत् कौसल्या मम दक्षिणां तथा द्विजातीं तान् सर्वान् लक्ष्मणार्चयः सर्वशः ततः सा पुरुषव्याघ्रः तद्धनं लक्ष्मणः स्वयं यथोक्तं ब्रह्मणीनां अदधा धनदो यथा अब्रवीद् बाष्पकलान् तिष्ठ तच्छोपजीविनः सम्प्रदाय बहुद्रव्यम् एकैकस्योपजीविनः लक्ष्मणस्य च यद्वेश्मा गृहं च यदिदं मम अशून्यं कार्यमेकैकं यावदागमनं मम इत्युक्त्वा दुःखितं सर्वं जनं तमुपजीविनम् उवाचेदं धनाध्यक्षं धनमानीयतामिति
ततो अस्य धनमाजह्रुः सर्वमेवोपजीविनः सरसा हि सुमहास्तस्त्र दर्शनीयो ह्यदृश्यत ततः स पुरुषव्याघ्रः तद्धनं सह लक्ष्मणः द्विजेभ्यो बालवृद्धेभ्यः कृपणेभ्यो ह्यदापयत् तत्रासीत् पिङ्गळो गार्ग्यः त्रिजटो नाम वै द्विजः क्षतवृत्तिर्वने नित्यं पालकुद्दाललाङ्गली तं वृद्धं तरुणी भार्या बालानादाय दारकान् अब्रवीद् ब्राह्मणं वाक्यं दारिद्र्येणाभिपीडिता अपास्य फालं कुद्दालं कुरुष्व वचनं मम रामं दर्शय धर्मज्ञं यदि किञ्चिदवाप्यसि सभार्याया वचः श्रुत्वा चाटीमाच्छाद्युच्छदां सा प्रातिष्ठत पन्थानं यत्र रामानिवेशनं भृग्वङ्गिरसमं दीप्य त्रिजटं जनसंसदि आपञ्चमया कक्ष्या यानैनं कच्चिदवारयत् स राजपुत्रमासाद्य त्रिजटो वाक्यमब्रवीत् निर्धनो बहुपुत्रोऽस्मि राजपुत्र महायशः क्षतवृत्तिर्वने नित्यं प्रत्यवेक्षस्व मामिति तामुवाच ततो रामः परिहाससमन्वितं गवां सहस्रमप्येकं न तु विश्राणितं मया परीक्षीपसि दण्डेन एव तावदवाप्यसि सशाटीं त्वरितः कक्ष्यां सम्भ्रान्तः परिवेश्यताम् आविध्य दण्डं चिक्षेप सर्वप्राणेन वेगितः सत्तीर्त्वा सरयूपारं दण्डस्तस्य कराच्युतः गोव्रजे बहु साहस्रे पपातोक्षणसन्निधौ तं परिष्वज्य धर्मात्मा तस्मात् सरयूतटात् आनयामास ता गोपैः त्रिजटायाश्रमं प्रति उवाच ततो रामः तं गार्यमभिहर्षयन् मन्युर्न खलु कर्तव्यः परिहासो ह्ययं मम इदं हि तेजस्तव यद्दुरत्ययं तदेव जिज्ञासितुमिच्छता मया इमं भवानरमभिप्रचोदितो वृणीष्व किं चेदपरं व्यवस्यति ब्रवीमि सत्येन न तेऽस्ति यन्त्राणा धनं हि यद्यन्मम विप्रकारणात् भवत्सु सम्यक् प्रतिपादनेन तत् मयार्चितं प्रीतियशस्करं भवेत् ततः स भार्यास्त्रिजटो महामुनिः गवामनीकं प्रतिगृह्य मोदितः यशोबलप्रीतिसुखोपबृंहणीः तदाशिषः प्रत्यवदन्महात्मनः स चापि रामः परिपूर्णपौरुषो महाद्धनं धर्मबलैरुपार्जितं योजयामास सुहृज्जने स्थिरात् यदार्हसम्मानवचः प्रचोदितः द्विजः सुहृद्भृत्य जनोऽथवा तथा दरिद्रभिक्षाचरणस्य यो भवेत् न तत्र कच्चिन्न बभूव तर्पितो यदार्ह सम्मानना दानसम्भ्रमैः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे 22 सर्गः।